हरिः ॐ मा गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वसो मम अहमजानि गर्भदमात्वमजासि गर्भदं गायत्री त्रिष्टुप् जागत्यानुष्टुप् पङ्क्त्या सह बृहत्युष्णिहा काकुत्सूचिभिः सम्मयन्तु त्वा द्विपदा जाश्चतुःपदास्त्रिपदा जाश्च खट्पदाः विच्छन्दा जाश्च सच्छन्दाः सूचिभिः सम्मयन्तु त्वा सहस्तोमाः सहछन्दस आवृताः सह प्रमारेखायाः सप्तदैव्याः पूर्वे पन्थामनुदृश्य धीरा अन्नवाले वीरे रथ्यो नरश्मीन्न जज्जाग्रतो दूरमुदैति दैवन्तादो सुप्तस्य तथैवैति दूरङ्गमञ्ज्योति काञ्ज्योतिरेकन्तन्न मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपसो मनि खेळो जज्ञे कृण्वन्ति वेदाते कोदेराः जदपूर्वञ्जक्षमन्ताः प्रजानान्तन्न मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरामृतं प्रजासु जसमान्नरिते किञ्चन कर्म क्रियते तन्न मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भावि यत्परिग्रहीतममृते न सर्वं येन जिज्ञासायते सप्ताहोता तन्न मे मनः शिवसङ्कल्पमस्तु जस्मिन् ऋचा सामजो भुङ्कि जस्मिन् प्रतिष्ठिता रतना भाविवाराः जस्मिन् श्वेतगुं सर्वमोतं प्रजानान्तन्न मे मनः शिवसङ्कल्पमस्तु सोकाराधिरसवानिव जन्मानुख्याने नीयते वीसोभृद्वाजिन इव यत्प्रतिष्ठञ्जादाजिरञ्जाविष्ठन् तन्न मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ मा सुशान्तिर्भवतु।